रोहिणी नक्षत्रजातकस्य धर्मपत्न्याः सुहासिनी नामधेयवत्याः पूर्वाभाद्रा नक्षत्रजातकस्य नन्दिनी नामधेयवत्याः अनुराधा नक्षत्रजातकस्य नारायणी हंसिनी नामधेयवत्याः अनुराधा नक्षत्रजातकस्य सहकुटुम्बानां यजमानस्य शेषसायिगोत्रोद्भवस्य श्रीनिवासनामधेयस्य श्रवणनक्षत्रजातकस्य धर्मपत्न्याः लावण्यानामधेयवत्याः भरणी नक्षत्रजातकस्य जिष्णुनामधेयस्य मूलानक्षत्रजातकस्य प्रियाञ्जलीनामधेयवत्याः मूलानक्षत्रजातकस्य सहकुटुम्बानां यजमानस्य हरितसगोत्रोद्भवस्य सीताराम अवधानिनामधेयस्य धर्मपत्न्याः श्रीलक्ष्मीनामधेयवत्याः सहकुटुम्बानां यजमानस्य भारद्वाजगोत्रोद्भवस्य वेङ्कटरङ्गनाथनामधेयस्य धर्मपत्न्याः सौभाग्यपूर्णिमानामधेयवत्याः अलेख्यानामधेयवत्याः सहकुटुम्बानां यजमानस्य रामानुजगोत्रोद्भवस्य प्रवीणकुमारनामधेयस्य धर्मपत्न्याः सौभाग्यवल्लीनामधेयवत्याः सहस्रनामधेयवत्याः सहकुटुम्बानां यजमानस्य श्रीवत्सगोत्रोद्भवस्य श्रीवत्सवंशीकृष्णनामधेयस्य धर्मपत्न्याः साहितीनामधेयवत्याः सहकुटुम्बानां यजमानस्य भौगुल्लगोत्रोद्भवस्य निरञ्जनरेड्डिनामधेयस्य धर्मपत्न्याः राजेश्वरीदेवीनामधेयवत्याः पुनर्वसुनक्षत्रजातकस्य श्रावणीनामधेयवत्याः शरश्चन्द्रनामधेयस्य सुधीर्रेड्डिनामधेयस्य सुगुणानामधेयवत्याः सुचर्वितानामधेयवत्याः राजवर्धन्नामधेयस्य ईश्वररेड्डिनामधेयस्य तुलिसम्मानामधेयवत्याः सहकुटुम्बानां यजमानस्य वार्धूलसगोत्रोद्भवस्य कस्तूरीफणिमाधवनामधेयस्य आश्लेषानक्षत्रजातकस्य धर्मपत्न्याः रागसुधानामधेयवत्याः हस्तानक्षत्रजातकस्य कृत्तिका चिन्मयीनामधेयवत्याः आरुद्रानक्षत्रजातकस्य चिन्मयी कार्तिकेयानामधेयवत्याः आरुद्रानक्षत्रजातकस्य सहकुटुम्बानां यजमानस्य अनुपालगोत्रोद्भवस्य कंदाल विजयभास्कररेड्डिनामधेयस्य धर्मपत्न्याः पद्मावतीनामधेयवत्याः कृत्तिकानामधेयवत्याः जयसाहितरेड्डिनामधेयस्य मोहनरेड्डिनामधेयस्य पुष्पलतानामधेयवत्याः सहकुटुम्बानां यजमानस्य शालङ्कायनसगोत्रोद्भवस्य गौरीशङ्करनामधेयस्य धर्मपत्न्याः वाणीनामधेयवत्याः सहकुटुम्बानां यजमानस्य श्रीवत्सगोत्रोद्भवस्य श्रीहर्षानामधेयवत्याः धर्मपत्न्याः दीपिकानामधेयवत्याः ईशान्नामधेयस्य सहकुटुम्बानां यजमानस्य कौण्डिन्यसगोत्रोद्भवस्य सायिदिनकरनामधेयस्य धर्मपत्न्याः बिन्दूनामधेयवत्याः देवांशनामधेयस्य सहकुटुम्बानां यजमानस्य अस्य यजमानस्य श्रीमान् श्रीमतः गोत्रोद्भवस्य गौतमसगोत्रोद्भवस्य सोमशेखररावनामधेयस्य उत्तराभाद्रा नक्षत्रजातकस्य धर्मपत्न्याः सायि अश्विनीनामधेयवत्याः अश्विनीनक्षत्रजातकस्य श्री अतिथीनामधेयवत्याः शिवकामेश्वरी अनघानामधेयवत्याः माता गिरिजानामधेयवत्याः सहकुटुम्बानां यजमानस्य पविणपल्लगोत्रोद्भवस्य नागवेङ्कटसतीशनामधेयस्य रेवतीनक्षत्रजातकस्य धर्मपत्न्याः कस्तूरी राधिकानामधेयवत्याः भरणीनक्षत्रजातकस्य नन्दिता निडवोलुनामधेयवत्याः अनुराधानक्षत्रजातकस्य सहकुटुम्बानां मालोद्गोत्रोद्भवस्य देवेन्दरसिंहनामधेयस्य पूर्वाषाढानक्षत्रजातकस्य धर्मपत्न्याः अंकितानामधेयवत्याः कृत्तिकानक्षत्रजातकस्य शिवाङ्कुनामधेयस्य श्रवणानक्षत्रजातकस्य ऋषाङ्कुनामधेयस्य स्वातीनक्षत्रजातकस्य सहकुटुम्बानां यजमानस्य जमदग्निगोत्रोद्भवस्य विश्वजित् प्रतापसिंहराणेनामधेयस्य श्रवणानक्षत्रजातकस्य धर्मपत्न्याः देवीयानामधेयवत्याः उत्तराषाढानक्षत्रजातकस्य ऐश्वर्यानामधेयवत्याः श्रवणानक्षत्रजातकस्य अरुन्धतीनामधेयवत्याः हस्तानक्षत्रजातकस्य सहकुटुम्बानां यजमानस्य भारद्वाजगोत्रोद्भवस्य दामेर्लवेङ्कटपोलनागरामप्रसादनामधेयस्य स्वातीनक्षत्रजातकस्य धर्मपत्न्याः किरानीनामधेयवत्याः आश्लेषानक्षत्रजातकस्य सायि नागकामेश्वरी श्रीलास्यानामधेयवत्याः शतभिषानक्षत्रजातकस्य सायि षण्मुखा आशिष्नामधेयस्य धनिष्ठानक्षत्रजातकस्य सहकुटुम्बानां यजमानस्य वेपकायगोत्रोद्भवस्य नागश्रीनिवासरावनामधेयस्य रेवतीनक्षत्रजातकस्य धर्मपत्न्याः कोटेश्वरीनामधेयवत्याः सहकुटुम्बानां यजमानस्य कौशिकसगोत्रोद्भवस्य मूलवेङ्कटसत्यसुब्रह्मण्यन्नामधेयस्य मूलानक्षत्रजातकस्य धर्मपत्न्याः मातङ्गीनामधेयवत्याः उत्तराभाद्रानक्षत्रजातकस्य सायि सूर्यतेजनामधेयस्य शतभिषानक्षत्रजातकस्य सहकुटुम्बानां यजमानस्य शिवगोत्रोद्भवस्य सुरेशरेड्डिनामधेयस्य पुष्यमीनक्षत्रजातकस्य धर्मपत्न्याः लतानामधेयवत्याः अश्विनीनक्षत्रजातकस्य सहकुटुम्बानां यजमानस्य यापालगोत्रोद्भवस्य महित्सायिरेड्डिनामधेयस्य मखानक्षत्रजातकस्य धर्मपत्न्याः नव्यानामधेयवत्याः मखानक्षत्रजातकस्य सहकुटुम्बानां यजमानस्य शङ्कुपालगोत्रोद्भवस्य
जगदीष्ताण्डालं नामधेयस्य उत्तराषाढानक्षत्रजातकस्य धर्मपत्न्याः लीलाप्रियाङ्कानामधेयवत्याः रोहिणीनक्षत्रजातकस्य महिकारेड्डिनामधेयवत्याः मखानक्षत्रजातकस्य राजारेड्डिनामधेयस्य नीलाकुमारीनामधेयवत्याः सहकुटुम्बानां यजमानस्य भारद्वाजसगोत्रोद्भवस्य राजीवकुमारनामधेयस्य चित्तानक्षत्रजातकस्य धर्मपत्न्याः शान्तिनामधेयवत्याः भरणीनक्षत्रजातकस्य अक्षयतानामधेयवत्याः अनुराधानक्षत्रजातकस्य सहकुटुम्बानां यजमानस्य कौण्डिन्यसगोत्रोद्भवस्य वेङ्कटसुब्बरायशास्त्रिनामधेयस्य मखानक्षत्रजातकस्य धर्मपत्न्याः वेङ्कटसूर्यलक्ष्मीनामधेयवत्याः पुष्यमीनक्षत्रजातकस्य अनिलनामधेयस्य भरणीनक्षत्रजातकस्य सहकुटुम्बानां यजमानस्य कौण्डिन्यसगोत्रोद्भवस्य मुरळीकोटानामधेयस्य रुद्रानक्षत्रजातकस्य धर्मपत्न्याः अनुपमश्रीनामधेयवत्याः श्रवणानक्षत्रजातकस्य अक्षरचन्दन्नामधेयस्य अश्विनीनक्षत्रजातकस्य सहकुटुम्बानां यजमानस्य विश्वामित्रमहर्षिगोत्रोद्भवस्य माधवीनामधेयवत्याः सहकुटुम्बानां यजमानस्य भारद्वाजसगोत्रोद्भवस्य श्रीनिवासराव कनितिनामधेयस्य पूर्वाभाद्रानक्षत्रजातकस्य धर्मपत्न्याः शान्तकुमारीनामधेयवत्याः ज्येष्ठानक्षत्रजातकस्य सहकुटुम्बानां यजमानस्य कश्यपगोत्रोद्भवस्य बंडी वेंकटेश्वरलुनामधेयस्य धर्मपत्न्याः भाग्यलक्ष्मी नामधेयवत्याः पुब्बानक्षत्रजातकस्य कार्तीक नामधेयस्य मृगशिरानक्षत्रजातकस्य रम्यकृष्णानामधेयवत्याः स्वातीनक्षत्रजातकस्य कल्याण चक्रवर्तीनामधेयस्य स्वातीनक्षत्रजातकस्य काव्यकल्वानामधेयवत्याः विशाखानक्षत्रजातकस्य अद्वैतानामधेयवत्याः श्रवणानक्षत्रजातकस्य सहकुटुम्बानां यजमानस्य उपनकुलगोत्रोद्भवस्य बुद्धा सतीशकुमारनामधेयस्य धर्मपत्न्याः निखिलानामधेयवत्याः सायि नागवेङ्कट सत्ययोषिका श्रीलक्ष्मीनामधेयवत्याः सहकुटुम्बानां यजमानस्य पेद्दपत्रिगोत्रोद्भवस्य लोहितरेड्डिनामधेयस्य धर्मपत्न्याः सन्ध्यारेड्डिनामधेयवत्याः विवांशरेड्डिनामधेयस्य सहकुटुम्बानां यजमानस्य पालकोल्लुगोत्रोद्भवस्य सुधाकररेड्डिनामधेयस्य श्रवणानक्षत्रजातकस्य धर्मपत्न्याः सोनी चैतन्यलहरीनामधेयवत्याः पूर्वाभाद्रानक्षत्रजातकस्य अनादित्यारेड्डिनामधेयस्य पुब्बानक्षत्रजातकस्य वेद आदित्यारेड्डिनामधेयस्य मृगशिरानक्षत्रजातकस्य सहकुटुम्बानां जलनिधिगोत्रोद्भवस्य रमाज्योतिनामधेयवत्याः आरुद्रानक्षत्रजातकस्य सहकुटुम्बानां यजमानस्य हरितसगोत्रोद्भवस्य श्रीवेङ्कटरमणनामधेयस्य धर्मपत्न्याः विजयलक्ष्मीनामधेयवत्याः कीर्तनानामधेयवत्याः सहकुटुम्बानां यजमानस्य पैडिपालगोत्रोद्भवस्य नागवेङ्कटराधाकृष्णनामधेयस्य रुद्रानक्षत्रजातकस्य धर्मपत्न्याः शैलजानामधेयवत्याः हस्तानक्षत्रजातकस्य मनीषानामधेयवत्याः मखानक्षत्रजातकस्य वर्षानामधेयवत्याः मृगशिरानक्षत्रजातकस्य वेङ्कटवरुणदेवनामधेयस्य मृगशिरानक्षत्रजातकस्य सहकुटुम्बानां यजमानस्य कनकायगोत्रोद्भवस्य पल्लिकृष्णारेड्डिनामधेयस्य भरणीनक्षत्रजातकस्य रामिरेड्डिनामधेयस्य जानकीनामधेयवत्याः सहकुटुम्बानां यजमानस्य हरितसगोत्रोद्भवस्य शिवकुमारनिठलानामधेयस्य श्रवणानक्षत्रजातकस्य धर्मपत्न्याः कृष्णश्रीनामधेयवत्याः धनिष्ठानक्षत्रजातकस्य सायि शरन्नामधेयस्य चित्तानक्षत्रजातकस्य सायि स्मरन्नामधेयस्य पुब्बानक्षत्रजातकस्य गोपालकृष्णनामधेयस्य उषासुन्दरीनामधेयवत्याः सहकुटुम्बानां यजमानस्य मुडिमिल्लगोत्रोद्भवस्य मल्लिकार्जुन एम्मेनामधेयस्य रोहिणीनक्षत्रजातकस्य धर्मपत्न्याः उषाराणीनामधेयवत्याः कृत्तिकानक्षत्रजातकस्य हृषिकेशरेड्डिनामधेयस्य शतभिषानक्षत्रजातकस्य श्रेयानामधेयवत्याः रोहिणीनक्षत्रजातकस्य सहकुटुम्बानां यजमानस्य वेन्नकुलगोत्रोद्भवस्य सागर्माल्यावन्तं नामधेयस्य पूर्वाभाद्रानक्षत्रजातकस्य धर्मपत्न्याः शिल्पानामधेयवत्याः पूर्वाषाढानक्षत्रजातकस्य सहकुटुम्बानां यजमानस्य पक्षन्तलगोत्रोद्भवस्य पालकराजुनामधेयस्य धर्मपत्न्याः फनीनामधेयवत्याः हस्तानक्षत्रजातकस्य किरण्नामधेयस्य हस्तानक्षत्रजातकस्य नागरवलिकानामधेयवत्याः श्रवणानक्षत्रजातकस्य कुन्दन्कुमारनामधेयस्य रुद्रानक्षत्रजातकस्य हेमचन्द्रानामधेयवत्याः पुष्यमीनक्षत्रजातकस्य सहकुटुम्बानां यजमानस्य कनिकर्लगोत्रोद्भवस्य तारङ्गालटिकन्याकुमारनामधेयस्य आश्लेषानक्षत्रजातकस्य धर्मपत्न्याः गौतमीनामधेयवत्याः मूलानक्षत्रजातकस्य देदीप्यनामधेयवत्याः रेवतीनक्षत्रजातकस्य मल्लिकाम्बानामधेयवत्याः सहकुटुम्बानां यजमानस्य जैमिनीगोत्रोद्भवस्य कुमार फणीन्द्रवर्मा महदेवनामधेयस्य रुद्रानक्षत्रजातकस्य धर्मपत्न्याः लिखितानामधेयवत्याः भरणीनक्षत्रजातकस्य श्यामवर्मानामधेयवत्याः सहकुटुम्बानां यजमानस्य वेन्नलगोत्रोद्भवस्य मेलिपेद्दि बापूरेड्डिनामधेयस्य धर्मपत्न्याः श्रीलतानामधेयवत्याः
यशोधानामधेवत्याः श्रीचरण्रेड्डिनामधेयस्य श्रीविभवन्रेड्डिनामधेयस्य सह कुटुम्बानां यजमानस्य ऐनकालगोत्रोद्भवस्य नरेशनामधेयस्य अनुराधानक्षत्रजातकस्य धर्मपत्न्याः श्रुतीनामधेवत्याः उत्तराफल्गुनीनक्षत्रजातकस्य सह कुटुम्बानां यजमानस्य वामनपालगोत्रोद्भवस्य सोमसुन्दररेड्डी कर्रीनामधेयस्य मूलानक्षत्रजातकस्य धर्मपत्न्याः सत्यप्रत्यूषानामधेवत्याः मृगशिरानक्षत्रजातकस्य सह कुटुम्बानां यजमानस्य संसट्लगोत्रोद्भवस्य भारतं रामप्रसादनामधेयस्य रेवतीनक्षत्रजातकस्य धर्मपत्न्याः लक्ष्मीनामधेवत्याः उत्तराफल्गुनीनक्षत्रजातकस्य सह कुटुम्बानां यजमानस्य कुञ्जर्लगोत्रोद्भवस्य रञ्जित्कुमार तातीरेड्डिनामधेयस्य आरुद्रानक्षत्रजातकस्य श्रीनिवासरेड्डिनामधेयस्य सुलोचनानामधेवत्याः श्रीलक्ष्मीनामधेवत्याः ऐश्वर्यानामधेवत्याः कीर्तिरेड्डिनामधेयस्य सह कुटुम्बानां यजमानस्य मौद्गल्यसगोत्रोद्भवस्य सायिकृष्णानामधेयस्य शतभिषानक्षत्रजातकस्य सह कुटुम्बानां यजमानस्य वैनोल्लगोत्रोद्भवस्य रवीन्दररेड्डिनामधेयस्य धर्मपत्न्याः रमादेवीनामधेवत्याः रूपेशनामधेयस्य मौनिकानामधेवत्याः सुष्मानामधेवत्याः माहीधरनामधेयस्य ऋष्वेन्धरनामधेयस्य लास्यानामधेवत्याः रुक्मानामधेवत्याः चन्द्रकलानामधेवत्याः सात्विक्नामधेयस्य ऋत्विक्नामधेयस्य सरितानामधेवत्याः सह कुटुम्बानां यजमानस्य पशुपुनूलगोत्रोद्भवस्य भार्गव आत्मूरीनामधेवत्याः मूलानक्षत्रजातकस्य धर्मपत्न्याः नूतन्नामधेयस्य मृगशिरानक्षत्रजातकस्य वाग्मीनामधेवत्याः रोहिणीनक्षत्रजातकस्य होमिकानामधेवत्याः पुष्यमीनक्षत्रजातकस्य सह कुटुम्बानां यजमानस्य रेचर्लगोत्रोद्भवस्य श्रीधर कोगण्डिनामधेयस्य रेवतीनक्षत्रजातकस्य धर्मपत्न्याः लक्ष्मी शिवपार्वतीनामधेवत्याः उत्तराषाढानक्षत्रजातकस्य श्रीवंशीकृष्णचौधरीनामधेवत्याः आरुद्रानक्षत्रजातकस्य सिंतश्रीसरोजिनीनामधेवत्याः उत्तराभाद्रानक्षत्रजातकस्य सह कुटुम्बानां यजमानस्य आदिनोल्लगोत्रोद्भवस्य सोमशेखररेड्डी आल्लानामधेयस्य पूर्वाभाद्रानक्षत्रजातकस्य धर्मपत्न्याः भार्गवीनामधेवत्याः उत्तराभाद्रानक्षत्रजातकस्य हेमश्रीनामधेवत्याः पुनर्वसुनक्षत्रजातकस्य चार्विकानामधेवत्याः रेवतीनक्षत्रजातकस्य सह कुटुम्बानां यजमानस्य पमिडिपल्लगोत्रोद्भवस्य कोल्लिश्रीकान्तरेड्डिनामधेयस्य पुष्यमीनक्षत्रजातकस्य धर्मपत्न्याः देवीप्रियानामधेवत्याः वेदव्यासनामधेयस्य धात्रेशनामधेयस्य सह कुटुम्बानां यजमानस्य कश्यपगोत्रोद्भवस्य रघुवीरनामधेयस्य उत्तराफल्गुनीनक्षत्रजातकस्य धर्मपत्न्याः श्रीचरणीनामधेवत्याः पुष्यमीनक्षत्रजातकस्य सायिजयकेतन्नामधेयस्य अमृतसायिश्रीनामधेवत्याः जनार्थन्नामधेयस्य विजयानामधेवत्याः सह कुटुम्बानां यजमानस्य पमिडिपल्लगोत्रोद्भवस्य श्रीनिवासरेड्डिनामधेयस्य पुष्यमीनक्षत्रजातकस्य धर्मपत्न्याः दीप्तीनामधेवत्याः पूर्वाषाढानक्षत्रजातकस्य सह कुटुम्बानां यजमानस्य हरितसगोत्रोद्भवस्य दुर्गाप्रसादनामधेयस्य श्रवणानक्षत्रजातकस्य धर्मपत्न्याः लक्ष्मीसौन्दर्यवल्लीनामधेवत्याः पूर्वाषाढानक्षत्रजातकस्य लितिकश्रीनामधेवत्याः भरणीनक्षत्रजातकस्य मोक्षश्रीनामधेवत्याः पुब्बानक्षत्रजातकस्य स्वराज्यं नामधेवत्याः ज्येष्ठानक्षत्रजातकस्य सह कुटुम्बानां यजमानस्य अस्य यजमानस्य विजयमहर्षिगोत्रोद्भवस्य वेणुपोकिलीनामधेयस्य रोहिणीनक्षत्रजातकस्य धर्मपत्न्याः योजनानामधेवत्याः ज्येष्ठानक्षत्रजातकस्य सह कुटुम्बानां यजमानस्य ऐनकुलगोत्रोद्भवस्य कोडुपर्तिलिङ्गमूर्तिनामधेयस्य धर्मपत्न्याः माधवीनामधेवत्याः समीर्नामधेयस्य सौम्यानामधेवत्याः श्रीतल्नामधेयस्य सायिदेवांशनामधेयस्य सह कुटुम्बानां यजमानस्य तानोल्लगोत्रोद्भवस्य नरेन्द्ररेड्डी गड्डंनामधेयस्य पुष्यमीनक्षत्रजातकस्य धर्मपत्न्याः गीतानामधेवत्याः धनिष्ठानक्षत्रजातकस्य श्रीजित्नामधेयस्य श्रीनिधिनामधेयस्य बुच्चिरेड्डिनामधेयस्य राधानामधेवत्याः सह कुटुम्बानां यजमानस्य पैडिपालगोत्रोद्भवस्य कासर्लजीवनरेड्डिनामधेयस्य धर्मपत्न्याः सरलानामधेवत्याः सायिसिंहारेड्डिनामधेयस्य सहस्रानामधेवत्याः माता लक्ष्मीनामधेवत्याः सह कुटुम्बानां यजमानस्य पैडिपालगोत्रोद्भवस्य कासर्लविजयसागररेड्डिनामधेयस्य धर्मपत्न्याः सन्ध्यानामधेवत्याः श्रीधन्रेड्डिनामधेयस्य श्रीहित्रेड्डिनामधेयस्य सह कुटुम्बानां यजमानस्य उलिकेश्वरगोत्रोद्भवस्य हरिकृष्णप्रसाद कुप्पिलीनामधेयस्य पुष्यमीनक्षत्रजातकस्य धर्मपत्न्याः प्रियाङ्कानामधेवत्याः उत्तराफल्गुनीनक्षत्रजातकस्य नरसिंहारावनामधेयस्य राजेश्वरीनामधेवत्याः विहान्नामधेयस्य
अव्यान्नामधेयस्य सह कुटुम्बानाम् आयुष्याभिवृद्ध्यर्थम् धर्मवत्याः शान्तिराम्याः चिरञ्जीवी हारिकाराम्यस्य यजमानस्य मातुः परमेश्वरीनाम्याः आयुष्याभिवृद्ध्यर्थं सम्पूर्णारोग्यफलसिद्ध्यर्थं ओम तदमानसगोत्रः जलनिधिगोत्रः नागलक्ष्मीनाम्याः संध्या साई दुर्गा भवानी नाम देश क्या प्रसन्नदीप नाम देश क्या श्याम कुमार नाम देश क्या आयुष्याभिवृद्ध्यर्थं कुक्षोदसागरा सर्वे सप्तदेवा वसुंधरा अर्घ्वेदो दशरवेदसामवेदो शत्रुणः अंगे सहिताः सर्वे कलशामसमाश्रिताः नागलसे एषुधावत पवित्रे परिषुच्यते उक्तेर्यज्ञेषु वर्तते आपोवायदकं सर्वं विश्वा भूतान्याप प्राणापाप पशवापो नमापो मृतमाप स्मराणापो विराणाप स्वराणापश्चन्दागुश्चापो यजोगुश्चाप सत्यमाप सर्वा देवता आपो भूर्भुवस्वरापवो नीचो भगवता बृहस्पति नर्मदे सिंधु कावेरी जलेष्मन् सन्निधिं गुरु आयान्त कलशोदकेन देवं संप्रोक्ष पूजा द्रव्यानि संप्रोक्ष आत्मानं च संप्रोक्ष स्थलानि च संप्रोक्ष ततः गणपति प्रार्थनं पुष्पालि युक्तं पట్టుకొని गणपतिకి నమస్కరించుకోండి గోత్రం పసుపునోలు గోత్రః श्रेयांश राम देश का रियांश राम देश का रुद्रांश राम देश का अवितलक्ष्मी राम देश का राधम राम देश का आयुष्याभिवृद्ध्यर्थं स्थापयामि पूजयामि सूर्यवस्त्रन्तमनुपदे मृडयान स्वस्ति अमृतं वै प्राणामृतमापः प्राणानेवधा स्थानपवैदे स्वामिन् सर्वजगन्नाथ एवत्पूजावसानकं तावत् वन्दिरित भावेन बिम्बेष्मन् सन्निधिं कुरु अक्षद्रव्यं सजवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजानन पद्मार्कं गजानन महर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे श्रीमहागणाधिपतये नमः ध्यायामि आवाहयामि सुवर्णरत्नखचित हेमसिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्धाचमनीं समर्पयामि स्नपयामि ओम अभविष्टामि भवस्तानुभूत्यतरातना प्रतिप्रसोदास्तानो मुञ्चन्त्वकं हसः भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षप्रेत्राः स्त्रैरङ्गैः सुष्ठुवांसस्तनोभिः व्यसेम देवहितं यदायुः स्वस्तिनः पूषा विश्ववेदाः स्वस्तिनो बृहस्पतिर्दधातु ओम याः फलनेर्याः फलापुष्पायाश्च पुष्पिणीः श्री महागणाधिपतये नमः नारिकेल फलोदकस्नानं समर्पयामि महेरणाय चक्षसे औषधेरव मातरः आपो जनेथा जनः स्नानान्ते शुद्ध आचमनीं समर्पयामि ओम भोस्रा स्मश्न्यान्निर्शापधेनुसुतया पूयमानः श्री महागणाधिपतये नमः वस्त्रयुग्मं समर्पयामि श्री महागणाधिपतये नमः यज्ञोपवीतार्थे अक्षतं समर्पयामि ईश्वरेकं सर्वभू श्री महागणाधिपतये नमः दिव्य श्री परिमल चंद्रं समर्पयामि श्री महागणाधिपतये नमः आभरणार्थलंकरणार्थे अक्षतान् समर्पयामि श्री महागणाधिपतये नमः हरिद्र कुंकुमं समर्पयामि दिव्य द्रव्यानि समर्पयामि अक्षत्रपूज्यस्य ओम एकदन्ताय नमः ओम कपिलाय नमः ओम लंबोदराय नमः अगरबत्ती
మీరు దోశలు పెట్టండి, ఆవిడ దోశట్లోంచి తీసుకుని చేయండి చక్కగా. అలా పెడుతూ ఉండండి ఆవిడ దోశట్లోంచి. ఓం వక్రతుండాయ నమః, ఓం శూర్పకర్ణాయ నమః, ఓం హేరంబాయ నమః, ఓం స్కందపూర్వజాయ నమః, ఓం సర్వసిద్ధిప్రదాయకాయ నమః, కుమారగురవే నమః, శ్రీ మహాగణాధిపతయే నమః. అగరబత్తి నానావిధపరమలమంత్రపుష్పాక్షతభుజాం సమర్పయామి. అగ్రే సర్వదేవానాం ధూపోయం ప్రతిదృశ్యతాం. నీళ్ళు విడిచిపెట్టండి, ఇలాగ ఉంచేయండి, దాని పళ్ళెల్లో ఉంచేసేయండి. ఇలా పెట్టేసి నీళ్ళు చల్లండి. ఓం భూర్భువస్వః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ సత్యేంద్వర్తేన బర్హింజామి. శ్రీ మహాగణాధిపతే నమః. అమృతనివేదనం సమర్పయామి. ఓం ప్రాణాయ స్వః, ఓం అపానాయ స్వః, ఓం జ్ఞానాయ స్వః, ఓం ఉదానాయ స్వః, ఓం సమానాయ స్వః, ఓం బ్రహ్మణే స్వః. నీళ్ళు చూపించి 3 సార్లు వదిలిపెట్టండి. మధ్య మధ్యపానం సమర్పయామి. అమృతాపధానం సూత్రవోసం సమర్పయామి. హస్తో ప్రక్షాళయామి, పాద ప్రక్షాళయామి, శుద్ధ ఆచమనం సమర్పయామి. ఓం తాంబూలం భోగే బలేర్నాగబలేర్తు ముక్తా చూర్ణేన సంయుక్తం తాంబూలం ప్రతిదర్శతాం. తాంబూలం సమర్పయామి. తేజో నీరాజనం దధాతి. కర్పూరం తీసుకోండి. ఓం సమ్రాజం చ విరాజం చ విశ్రేర్యాచనో గ్రహే లక్ష్మీ రాష్ట్రస్తయాం గదయామాసకం సుజామసి. నీళ్ళు విడిచిపెట్టి చూపించండి. సంతత శ్రేయస్సు సమస్త మంగళాన్ని భవంతు, నిత్య శ్రేయస్సు నిత్య మంగళాన్ని భవంతు. శ్రీ మహాగణాధిపతయే నమః. ఆనంద కర్పూర దివ్య మంగళ సుందర సందోహ తేజో నీరాజనం దృశ్యామి. అక్షతలు ఆయుద్ధేహి యశోదేహి శ్రేయం సౌఖ్యం చ దేహిమే పుత్రాన్ పౌత్రాన్ పౌత్రాంస దేహిమే గణనాయక వక్రతుండ మహాకాయ కోటి సూర్య సమప్రభ నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా. అక్షతలు నిలిపోయి శ్రీ మహాగణపతి దేవతా ప్రసాదం శిరసా గృహ్ణామి. సహస్రపరమాదేవి సదమూలాచిరాంజనం సర్వగం హరిత మే పాపం దూర్వాదు స్వప్రణాశిని. సోమనార్థే క్షేమాయ పునరాగమనాయ చ.